श्रीकालाश्यमाहात्म्यम् अद प्रथमोऽध्यायः 88 श्लोकम्। पुनर्मुनीश्वरा सर्वे दृष्ट्वा तु मणिकर्णिकां यजन्ति तावत्त्रिदयं जन्म जन्मान्तरार्जितं स्नात्वादविधिना सर्वे कृतमाध्यायिनीकक्रियाः सन्दर्भ्यदेव मुख्याञ्च कुशाक्षदिलोतकैः रत्नैः हिरण्यैवाशोभेत् दिव्यैः आभरणैरपि गन्धाद्यैः उपचारैः च विश्वनाथं प्रभोच च सोस्त्रैः स्तुत्वा महादेवं प्रणिपत्य पुनः पुनः मुक्तिमण्डपमासाद्य बभूवुर्विगतश्रमाः ततस्तु मेरुपार्श्वस्था केचिद् वृद्धास्तबोधनाः शिवभक्ता महोत्साहः शान्ता सत्यपरायणाः विष्णुवृद्धादयः सर्वे सम्भूय मुनिपुङ्गवाः आयाता स्वधुनीस्नानं कर्तुं विश्वे सदर्शनं तान् दृष्ट्वा विस्मिता सर्वे वसिष्ठाद्या मुनीश्वराः आगूय च मुनिश्रेष्ठान् अङ्गीकृत्याशनादिना प्रणव्य गन्धभङ्गैः च सैद्यबानीयबानतः कदश्रमान् समन्वीक्ष्य बभ्रच्युश्रद्धया सः कुतः किमर्थं युष्माभिः प्राप्तम् आनन्दगाननम् इति पृष्टास्तु ते सर्वे प्रत्युचुर्विनयान्विताः ऋषयः मुनीश्वरा वयं सर्वे मेरोराशन्नदेशतः श्रीमद्ब्रह्मपुरात् भ्राता ब्रह्मणादु पुरा कृतात् पदवाक्य प्रमाणज्ञैः पुराणज्ञैः पुरातनैः आनन्दवनमाहात्म्यं श्रुत्वा वाचमगोचरं पुण्यक्षेत्रेषु सर्वेषु परमानन्दगाननं पुण्यतीर्थेषु सर्वेषु विशिष्टा मणिकर्णिका सर्वेषु शिवलिङ्गेषु श्रीविश्वेषु महानिधिः सर्वेषु पुण्यकालेषु श्रेष्ठः सूर्येन्दुसङ्गमः सन्ध्यामठेषु सर्वेषु सर्वदेवालयेष्वपि अस्मद्देशे पुराणज्ञा वदन्त्येवं बहुश्रुताः आषाढमासमावास्या सोमवारेण संयुता आगमिष्यति तत्काले श्रीमती मणिकर्णिका उदक्वाः विश्वनाथ सन्निधौ कूर्मभृष्टका स्नानमात्रेण पापग्ने कैवल्यं च प्रयच्छति भगवान् विश्वनाथोऽपि विशालाक्षा समन्वितः ब्रह्म विष्णु महेन्द्राद्यै कुमाराभ्यां गणेश्वरैः द्वितीयमिव कैलासम् आरुह्य वृषभागनं प्रत्यक्षीभूय दयया भुक्तिमुक्ति प्रयच्छति इति च श्रुतमस्माभिः शिवदीताद्यधीश्वरात् शनित्रयोदशी साध्य परश्वः सोमवासरे दर्शे प्राप्ते महाभुजे किञ्चिदप्युदिते रवौ यूयं सर्वे शकास्माभिः स्नातुमर्गत तत्र तु इति तेषां वचः श्रुत्वा वसिष्ठादिमुनीश्वराः महत्या श्रद्धया युक्ता प्रोचुश्चैवं परस्परं व्यक्तीकर्तुं देशकालतीतलिङ्गविशेषकं पवित्रीकर्तुमस्मान् च महात्मानः समागताः वसिष्ठस्तु तदा प्राक् विलोक्य मुनिसत्तमान् एतैर्मुनीश्वरैः प्रोक्तं वचस्तथ्यं न संशयः सर्वेषु व्रतवृन्देषु शास्त्रोक्तं व्रतमुत्तमं शास्त्रोक्तेषु च सर्वेषु शिवव्रतम् अनुत्तमं शिवव्रतेषु सर्वेषु सोमवारव्रतं महत् सोमवारतपीवरा शिवरात्रि मुनीश्वराः त्रिकोटि शिवरात्रैस्तो दुर्यामा सोमवारका तत्राप्य आषाढमासस्थो दर्शपुण्यो विशेषतः
तस्मादवश्यं सान्निध्यं शम्भोरमिद तेजसः भविष्यति न सन्देहः कृतादा च वयं ध्रुवं भविष्याम प्रसादेन शिवस्य परमात्मनः मध्ये योगीश्वराणां तु शिवदीतो महत्तरः त्रिकालज्ञः सदस्याभिवनं तथ्यमेव हि इत्युक्त्वा मुनिशार्दूलो वसिष्ठकरुणाकरः आगतान् विष्णुवृद्धादीन् अभ्यङ्गस्नानपूर्वकम् अन्नै च षट्रसैर्युक्तैः सत्कराकृतपायसैः ताम्बूलै च शुभस्तै च सन्तोषमुनिपुङ्गवान् प्रदीक्ष्य तत्पुण्यकालमास्ते सर्वै मुनीश्वरैः अदाकदे पुण्यकाले सकला च मुनीश्वराः वसिष्ठविष्णुवृद्धाद्या सम्प्राप्य मणिकर्णिकाम्